आरम्भः भवतु। हरि ओम्। आमां हरि ओं ध्वनि आगच्छति वा? आमां श्रूयते। हरि ओम्। आं सम्यक् श्रूयते, ध्वनिः आगच्छति। वदतु। आं महोदय आगच्छति। अस्तु। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। सर्वेषाम् अत्र अस्मिन् कार्यक्रमे स्वागतमस्ति। भवतां कृते जन्माष्टमीपर्वणः हार्दिक्यः शुभकामनाः च। जन्माष्टमीपर्वणि संस्कृतसप्ताहोपलक्ष्ये संस्थान उत्तरप्रदेशसंस्कृतसंस्थानद्वारा गृहे गृहे संस्कृतं योजनान्तर्गते जायमानासु संस्कृतभाषाकक्षासु अद्य विविधाः प्रतियोगिताः आयोज्यन्ते। तासु भाषणप्रतियोगिता, गीतगायनप्रतियोगिता, श्रीमद्भगवद्गीता श्लोकपाठप्रतियोगिता च अत्र भविष्यन्ति। भारतीयपरम्पराम् अनुसृत्य कार्यक्रमस्य निर्विघ्नसमाप्त्यर्थं सर्वादौ सरस्वतीवन्दनां कुर्मः। सरस्वतीवन्दनानिमित्तम् अहं निवेदयामि प्रेमकान्त महोदयम्। हाँ, जुड़िए जुड़िए। महोदय एक क्षणं। सम्भवतः तस्य नेट्वर्क् समस्या वर्तते। अहम् अग्रे निवेदयामि सरस्वतीवन्दनानिमित्तं स्वाति धायगुणे भगिनी। स्वाति भगिनी। गायामि महोदय। नमो नमः। हम स्वाति धायगुडे। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमां आद्यां जगद्व्यापिनी वीणापुस्तकधारिणीम् अभयदां जाट्यान्धकारापहा हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदां। धन्यवादः। धन्यवादः स्वाति भगिन्यै अपि। अग्रे आयोजितानां प्रतियोगितानां ये नीरक्षीरविवेकिनः निर्णायकाः उपस्थिताः सन्ति तेषां परिचयं कारयितुं वाक्पुष्पैः स्वागतं कर्तुं च अहम् अस्माकं प्रशिक्षकं सचिन महोदयं अमित महोदयं निवेदयामि। अमित महोदय। आं धन्यवादाः। एकनिमेष, बहवः अत्र आगन्तुं प्रतीक्षारताः। अस्तु, धन्यवादाः भगिनी। तो इदानीं नमस्कारः सर्वेभ्यः। तो सर्वप्रथम अद्य उत्तरप्रदेशसंस्कृतसंस्थानेन सञ्चालितं
श्लोक प्रतियोगिता, गीता श्लोक संस्कृत गीत प्रतियोगिता तथा च भाषण प्रतियोगिता अद्य आयोज्यते। तत्र भवतां हार्दिकम् अभिनन्दनं स्वागतं च। अद्य अस्माकं महत् सौभाग्यम् अस्ति यत् अस्माकं मध्ये अत्र समागताः निर्णायकरूपेण अस्माकं प्रतियोगितायाः ये प्रतियोगिताः अत्र भवन्ति तेषां निर्णायकरूपेण श्रीमान आचार्य योगेश जी महाराज महोदयाः। एते महोदयाः अयोध्याधामतः सन्ति। महोदयाः श्रीरामकथा एवं श्रीमद्भागवतकथायाः वक्ता सन्ति। सम्प्रति महोदयाः श्रीमद्भगवद्गीता वैदिक न्यासस्य संरक्षकमण्डलस्य सदस्यः अपि वर्तन्ते। तो महोदयस्य स्वागतम् अभिनन्दनं करोमि। पुनश्च द्वितीयः श्रीमान नूतन विष्णु रेग्मी महोदयः सन्ति अत्र। तो महोदयस्य अपि स्वागतम् अभिनन्दनं करोमि। महोदयः सम्प्रति धरोहर संस्था उदयपुर मध्ये संस्कृत पाण्डुलिपि तत्र शोधम् इति भवति। तो तत्र संस्कृत मनुस्क्रिप्ट इति अस्ति, तत्र महोदयः कार्यं करोति, शोधकार्यं करोति। पुनश्च पूर्वं केन्द्रीय संस्कृत विद्यालये अनौपचारिक संस्कृत प्रशिक्षक रूपेण आसीत्। अनन्तरम् उत्तर प्रदेश संस्कृत संस्थाने अपि प्रशिक्षकः तथा च बाल संस्कृत मासिक पत्रिकायाः सह संपादकः अपि आसीत्। तो अहं महोदयस्य अपि स्वागतम् एवं अभिनन्दनं करोमि। पुनश्च अत्र अस्माकं ये प्रतियोगितायां भागं गृहीतवन्तः तेषामपि अत्र अस्मिन् प्रतियोगितायां स्वागतम् अभिनन्दनं। तथा च अन्ये ये अत्र आगताः तेषामपि अस्माकं प्रशिक्षकाः श्रीमान ओम दत्त महोदयः, डॉक्टर स्तुति भगिनी तथा च वैष्णवी भगिनी, दीपमाला भगिनी, भवतामपि सर्वेषां स्वागतम् अभिनन्दनम्। अस्तु, धन्यवादः। नमो नमः। भवतामपि स्वागतं महोदय। सम्प्रति अग्रे सरामः, यतोहि क्रमः अस्ति अधुना प्रतियोगितानाम्, अतः प्रतियोगिताभ्यः प्राक् नियमान् स्मारयामि एकवारं। यदा भवन्तः वदिष्यन्ति प्रस्तुति भविष्यति भवतां, तदा वीडियो उद्घाटनीयम् एव। द्वितीयमस्ति समयसीमायाः पालनं करणीयं। यथा भाषणप्रतियोगिता निमित्तं प्रत्येकछात्राय कालद्वयं त्रयं च पर्याप्तं। तथैव च गीतगायनस्य कृते कालत्रयं। गीताश्लोकपाठे केवलं 5 श्लोकानि एव सन्ति। अस्तु, अग्रे सरामः। सर्वादौ भविष्यति अस्माकं भाषणप्रतियोगिता। भाषणप्रतियोगिता निमित्त सर्वप्रथम अहम् आह्वयामि मृग्या शर्मा भगिनी। मृग्या भगिनी, आम्, वदतु भवती। एकक्षणं भगिनी, अहम् एकवारं भाषणप्रतियोगितायाः ये केऽपि सन्ति एकवारं तेषां नामानि वदामि अहम्। मृग्या शर्मा भगिनी, हर्षदा भङ्गले भगिनी, शशिबाला भगिनी, अमेयः प्रेमकान्तः च। अस्तु, आदौ अहम् आह्वयामि मृग्या भगिनी। मृग्या भगिनी, आगच्छतु, वदतु भवती। प्रणाम सर्वेभ्यो। नमः संस्कृताय। गत संस्कृत सप्ताहस्य स्वातन्त्र्यदिवसस्य च अद्य श्री कृष्ण जन्माष्टम्याश्च सर्वेषां कृते हार्दिक्या शुभकामना। अहं श्वेता शर्मा भट्टः अस्मि। उत्तरप्रदेश संस्कृत संस्थानस्य ऑनलाइन मार्गेण संस्कृताध्येत्री अस्मि। अद्य अस्मिन् प्रतियोगितायां प्रतिभागं करोमि। वर्तमान सर्वकारं प्रणम्य आभारं प्रकटयामि यद् देवीवाड़ी संस्कृत
शिक्षागृहे एव स्थित्वा पठितुं शक्नोमि। अयं मम सौभाग्यं यत् आदरणीया श्रीमती दीपमाला महोदया क्षम्यताम् अंतर्जालीय समस्या। कृपया यदि वीडियो उद्घाट्य वदन्ति चेत् वरं। मृग्या महोदया वीडियो अपि उद्घाटयतु। प्रतियोगितायां वीडियो अपि महत्वपूर्णम् अस्ति। जी जी महोदय। हरि ओम महोदय। हरि ओम सर्वेभ्यो। जी अयं मम सौभाग्यं यत् आदरणीया श्रीमती दीपमाला महोदयः प्रथमस्तरकक्षायां पठामि। अद्य अस्माभिः इतिहासपृष्ठेषु पुनरवलोकनीयं यदासन् 35-अष्टादशशतं तमे वर्षे लॉर्ड मैकाले इत्यस्य नूतना शिक्षानीतिः प्रविष्टा। तदा स्वभाषा संस्कृतस्य रक्षणार्थं महान् सङ्घर्षः आरब्धः। एषः संस्कृत-आङ्ग्लविवादः इति इतिहासे प्रसिद्धः, यस्य परिणामेन शनैः शनैः संस्कृतं तथा अन्य भारतीयभाषाः लुप्तिपथं प्रति प्रेरिताः। गुरुशिष्यपरम्परा च प्राय विलुप्ता। तदापि अस्माकं पूर्वजाः असङ्ख्यक्लेशान् सहित्वा एतत् अद्वितीयं ज्ञानरत्नं सूक्ष्मरूपेण रक्षितवन्तः, यत् पीढीपरम्परया अद्यापि प्रवहति। स्वातन्त्र्यदिवसस्य जन्माष्टम्याश्च शुभ अवसरे वयं योगेश्वर श्रीकृष्णस्य जीवनात् यत् शिक्षेम तत् न विस्मर्तव्यं। तत् यत् कथं कारागारे जन्म प्राप्ते आजीवनं दुष्टं मारितवान् बालकः तदापि जीवने कदापि पराजयं न स्वीकृतवान्। श्रीकृष्ण जन्माष्टमी उत्सवस्य सर्वोत्तमः उपायः अस्ति यत् वयं श्रीकृष्णस्य जीवनात् प्रेरणाम् आदाय यदि वयं तस्य दर्शितं मार्गम् अनुसरणं कर्तुं शक्नुमः, यद्यपि सः कतिपय% पर्यन्तं भवति, तर्हि अस्माकं जीवनं सार्थकं भविष्यति। तथा च उल्लेखनीयं यत् कृष्णः त्रयं सन्देशं ददाति। ज्ञानयोगः, भक्तियोगः, कर्मयोगः च, अर्थात् त्रय अपि अस्माकं जीवने महत्वपूर्णः सन्ति। वयं केवलं विश्वासी भूत्वा एव जीवितुं शक्नुमः। एवं वयं सर्वदा क्षम्यताम्। वयं केवलं विश्वासी भूत्वा एव जीवितुं शक्नुमः। एवं वयं सर्वदा निरन्तरं परिश्रमं कुर्वन्तः भवितव्यः। अस्माकं प्रत्येकस्मिन् कार्ये ईश्वरं साक्षी इति मत्वा ईश्वरस्य आशीर्वादं प्राप्नुमः। एतत् अस्माकं सफलतायाः कुञ्जी भवितुम् अर्हति। एते वचने अहं मम भाषणं समाप्तं करोमि। धन्यवादः यत् मम कृते एषः अवसरः दत्तः। धन्यवादः, प्रणामाश्च। धन्यवादः मृग्या भगिनी। अग्रे क्रमः अस्ति प्रेमकान्त महोदय। हरये परमात्मने तस्मै गोविन्दाय नमः। सिद्धो नमो नमः। कीर्तनीये कृष्णं सर्वेषां उत्तर हरि ओम। भवतः नेटवर्क समस्या वर्तते, भवतः ध्वनिः न आयाति सम्यक्तया।
आपकी आवाज नहीं आ रही है प्रेमकांत जी। अभी अधुना सम्यक् अस्ति, वदतु। अधुना आगच्छति? आमां, वदतु वदतु। क्लेशनाशाय गोविन्द पुनः गता। दाय नमो नमः। परमादरणीय अध्यक्ष महोदयः एवं अस्माकं गुरवः मम पाठे शिक्षार्थिनः च समाधाने संस्कृतं परमौषधम् इति विषयम् अधिकृत्य किञ्चित् वक्तुम् इच्छामि। या त्रुटयः ताः क्षन्तव्याः। आदरणीय महोदयाः, अद्यतनं विश्वं यद्यपि विज्ञान तंत्रज्ञानयोः प्रगतिं करोति, तथापि समाजे नाना प्रकार समस्याः प्रतिदिनम् उत्पद्यन्ते। नैतिक मूल्यानां ह्रासः जातः, परिवार विवादाः च जाताः, पर्यावरण नाशः, अंतर्राष्ट्रीय संग्रामाः च, नाशयातनं, मानसिक तनावः च, एते सर्वे वर्तमान जीवने द्रष्टव्याः। परन्तु किं समाधानम् अत्रैव संस्कृत भाषा जीवनौषधम् इति प्रकाशते। नैतिक जीवनस्य औषधं यथा संस्कृतवाणी अस्मान् शिक्षयति। किं शिक्षयति? सत्यं वद, धर्मं चर। यः मानवः एषा पद्धतिं यदि अनुसरति तस्य जीवनं समस्या मुक्तं भवति। सामाजिक सौहार्दस्य औषधमस्ति संस्कृतम् उद्घोषयति। किम् उद्घोषयति? वसुधैव कुटुम्बकम्। एषा भावना जाति पात भेदं युद्धदेशं च निवारयति। यदि मानसिक शान्तेः जाता तदा औषधम् अस्ति। भगवद्गीता संस्कृत भाषायामेव उपदिशति। योगः कर्मसु कौशलम्। योगाध्यानम् उपनिषदः। एतेन मनः शान्ति लभ्यते, मानसिक तनावः नश्यति। पर्यावरण रक्षणस्य औषधम् अपि अस्ति। वदति माता भूमि पुत्रो हम पृथिव्या। अर्थात माता भूमि पुत्रो हम पृथिव्या। यदि ऐसा भावना जीवने स्थाप्यते तर्हि पृथ्वी संरक्षणं प्रगति पालनं च सहजं भवेत्। विश्व प्रसंगा अद्य विश्वे युद्धस्य हिंसाया प्रदूषणस्य च छायाः व्याप्ता। यदि मानवता संस्कृतस्य अमृतवाणीं ग्राह्येत् तर्हि संपूर्ण जगतं शान्तेः सौहार्दस्य मैत्रीभावस्य च मार्गं यच्छेत्। यथा उत्तराणि मानवतायाः कृते एतत् सर्वम् अभिलक्ष्य अनेकाः सूक्तयः सन्ति। यथा सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया। यदा मानवस्य स्वजीवने एतत् प्रणं करिष्यति, यदि स्वार्थ पूर्तिं निरीक्ष्य स्वजीवने प्रकृति परोपकाराय यथा वृक्षाः भवन्ति, नमन्ति फलिनो वृक्षा, नमन्ति गुणिनो जनाः। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। एतानि सूक्तया दर्शयन्ति संस्कृतं जीवनस्य प्रकाशदीपः अस्ति। अतः अहं दृढतया मन्ये संस्कृतं सर्वसमस्याः निवारणाय परमौषधम् अस्ति। संस्कृतं विना समाधानं नास्ति, संस्कृतं विना संस्कारः नास्ति। अस्माभिः सर्वैः एकतायाः संकल्पः कर्तव्यः। यथा संस्कारः नागच्छति, यथा अहं पिपासितः अस्मि, यदि अहं वदति बालकाय जलम् आनय, सा चषकः माध्यमेन जलम् आनयति। अहं तं वदामि, अहं तु जलं कथिता चषका न, परन्तु सा कथिता चषकेन विना जलं कथम् आगच्छति। अहं वदिता यथा चषकेन विना जलं न आगच्छति, तथैव संस्कृतेन विना संस्काराः न आगच्छन्ति। एते मतबुद्धयाः
संस्कृतेः सर्वसमस्या समाधानं कर्तुं सक्षमाः सन्ति। संस्कृत संवर्धन समाजस्य शुद्धीकरणं शुभं करोतु कल्याणं आरोग्यं धन संपदा शत्रुबुद्धि विनाशाय दीपज्योति नमोस्तुते। यथा अन्यत् अस्ति पर्याप्तमस्ति महोदय, पर्याप्तमस्ति, समयः अभवत्, पर्याप्तम्। अस्तु, धन्यवादः चन्द्रकान्त महोदय। अग्रे अस्ति शशिवाला भगिनी। नमः सवायै सभापत्यश्च। विषयः अस्ति सर्वसमस्या समाधाने संस्कृतं परम औषधम्। ऐसा सामान्य युक्ति ही यत् संस्कृत भाषाया महत्वं दर्शयति। प्राचीना समृद्धा च ऐसा भाषा समस्या निराकारणे महत्वपूर्ण भूमिकां निर्वहति इति तात्पर्यम्। संस्कृते गहन ज्ञानं दर्शनं च विद्यते यत् विविध समस्यानां निराकरणाय भवितुम् अर्हति। देव भाषा संस्कृतं भारतीय संस्कृतेः दर्शनस्य च अभिन्न भागः अस्ति। अस्य साहित्ये वेदाः पुराणानि उपनिषदानि विशाला संग्रह अस्ति। येषु ज्ञान नीतिः जीवनस्य विविध पक्षेषु प्रकाशः प्रसारितः भवति। संस्कृतस्य अध्ययनेन न केवलं भाषायाः ज्ञानं वर्धते अपितु व्यक्तेः तार्किक चिन्तनस्य समस्या निराकरण कौशलस्य च उन्नतिः भवति। संस्कृतस्य अध्ययनेन व्यक्तिः जटिल समस्यानाम् अवगमने विश्लेषणे समाधाने च समर्थः अस्ति। तद् अतिरिक्तं संस्कृत साहित्ये समस्यानां निराकरणाय अनेकाः नैतिक दार्शनिक सिद्धान्ताः सन्ति। ये जीवनस्य सम्मुखीकरणे व्यक्तेः मार्गदर्शनं कर्तुं शक्नुवन्ति। लोकजीवनस्य सामाजिक जीवनस्य राष्ट्रीय जीवनस्य विकासः कर्तुं ऐसा भाषा समर्था अस्ति। सर्वेषां संस्काराणां प्रदानाय संस्कृतम् अति आवश्यकम्। संस्कारेण विना कोऽपि जनः उत्तम जीवनं जीवितुं न शक्नोति। वसुधैव कुटुम्बकं सदृश विचारः संस्कृत भाषायां वर्तन्ते। यया समग्र विश्वस्य समस्यानां समाधानः भवति। अपि च सर्वे भवन्तु सुखिनः सदृश पवित्र विचारः अपि संस्कृतियाम् एव वर्तते। अतः राष्ट्रीय एकतायै ऐसा भाषा समर्था अस्ति। न केवलं राष्ट्रीय एकतायै अपितु अंतर्राष्ट्रीय एकतायै ऐसा भाषा समर्था अस्ति। अन्ते वयं निश्चयेन वक्तुं शक्नुमः यत् संस्कृतं सर्वसमस्यानां समाधानार्थं परमम् औषधम् इति उक्तिः सत्यमेव अस्ति। एषा भाषा जीवनस्य सर्वान् रोगान् निवारयितुं समर्था अस्ति। अधुना अहं विरमामि एकेन श्लोकेन सह। यो न हृष्यति न द्वेष्टि न सोष्टि न काङ्क्षति
शुभाशुभ परित्यागी भक्ति मान्या समे प्रिया. धन्यवाद. जयतु संस्कृतम जयतु भारतम. धन्यवादः भगिनी. अग्रे क्रमः अस्ति हर्षदा भगिनी. हरि ओम सर्वेभ्यो नमो नमः अभिवादनञ्च. अद्य दिन अस्ति जन्माष्टमी. बहु शुभं दिनं. श्रावणमासस्य कृष्णपक्षस्य अष्टमी तिथिः. अद्य मम विषयः अस्ति सर्वसमस्यासमाधाने संस्कृतं परमौषधम्. अहं पूर्णरूपेण संस्कृतं न जानामि, किन्तु किञ्चित् किञ्चित् अहं जानामि. मह्यं संस्कृतं रोचते. संस्कृतभाषां सर्वासां भाषाणां जननी अस्ति. अत्र एका उक्तिः अस्ति यत् जनन्या सेवा सर्वश्रेष्ठा अस्ति. तस्मात् कारणात् वयं सर्वे जानीमः भाषा सर्वासां भाषाणां जननी अस्ति. जनन्या सेवायाः फलम् आयुरारोग्य ऐश्वर्यं वित्तं ज्ञानं यशो बलं वयं प्राप्नुमः. एकं लेखम् अहं पठितवती. अयं लेखः मराठी भाषायाम् अस्ति. तत् एकः श्लोकः अस्ति. सर्वरोगनिवारणार्थम् एतत् मन्त्र अस्ति. अच्युतानन्त गोविन्दं नामोच्चारणभेषजात् नश्यन्ति सकलाः रोगाः सत्यं सत्यं वदाम्यहम्. इतोपि अन्य अस्ति रामरक्षास्तोत्रम्. अन्तः रकारस्य उच्चारणम् 80 वारम् अस्ति. अनेन कारणेन मस्तिष्के सेरोटोनिन् नाम रसायनं स्रवति. तेन कारणेन बौद्धिक क्षमता, विचारे उच्चारणे स्पष्टता च वर्धते. अन्य एकं स्तोत्रम् अस्ति प्रज्ञाविवर्धनस्तोत्र. अस्य स्तोत्रस्य माहात्म्यम् अहं शब्देषु व्यक्तं कर्तुम् असमर्था अस्मि. एतस्य अनुभवं मया अनुभूयते. एतत् स्तोत्र पठनेन बुद्धि, फोटोग्राफिक मेमरी एतादृशं वर्धते. एकमेव स्तोत्र अस्ति विष्णुसहस्रनाम स्तोत्र. स्तोत्रस्य मन्त्राणां रोगनिवारणार्थं प्रचुरः प्रभावः अस्ति. ललितासहस्रनाम स्तोत्र अपि हृदयरोगनिस्सारणे अत्यन्तप्रभावी अस्ति. मस्तिष्के बहवः विचाराः सन्ति, किन्तु समयस्य अभावात् अहम् अत्र मम वक्तव्यं विरमामि. धन्यवादः. जयतु संस्कृतं जयतु भारतं. वदतु संस्कृतं प्रचारयतु संस्कृतं. धन्यवादः. धन्यवादः भगिनी. अग्रे अस्ति अमेयः. आगच्छतु आगच्छतु शाकानि क्रीणातु आगच्छतु कानि कानि शाकानि विद्यते अत्र कारवेल्यं कर्कटे भेण्डिः अस्ति किम् इच्छति किं मूल्यम् आलुकस्य केवल 20 रूप्यकाणि प्रति किलोमितम् अस्तु किलो परिमितं यच्छतु भेण्डिः अपि अर्ध किलो परिमितम् अवश्यम् इतोपि किम् आवश्यकं कर्कटेन यच्छतु अर्ध किलो परिमितं 10 रूप्यमूल्यमिताः मरीचिकाः अति यच्छतु शुद्धः आनीतः नास्ति प्लास्टिक् शिप्तः ददातु क्षम्यता प्लास्टिक् उपयोगः प्रदूषणकारकः अहं प्लास्टिक् शिप्तः न स्थापयामि एव अधुना किं करणीयं वस्त्रशिप्तः अपि क्रीणातु मूल्यं केवलं 5 रूप्यकाणि बहु उत्तमं ददातु मूल्यं कथयतु 95
रूप्यकाणि अस्तु शतरूप्यमूल्याकाणां धनपत्रं यच्छामि अस्तु हरि ओम् अनय महोदय एतत् तु नाटकमस्ति खलु अत्र भाषणप्रतियोगितायाम् एतस्य गणना न भविष्यति क्षम्यताम् विषयः तत्र लिखितः आसीत् भवतु भवतु एतदपि नाटके यद् भाष्यमानं आमां किन्तु गणना कुर्यामः वा करणीया वा उत्साहं अस्तु दृष्ट्वा इति अस्तु अग्रे सारयतु सञ्चालिका भाषण प्रतियोगिताः अत्रैव समाप्ताः। अग्रे अस्ति संस्कृतगीतप्रतियोगिता। गीतप्रतियोगितायाः प्रतिभागिनः सन्ति वर्षारानी भगिनी, सुषमा अग्रवाल भगिनी, मधु श्रीवास्तव, स्वाति धायगुणे भगिनी। क्षम्यतां गीता श्लोकपाठ प्रतियोगिता वर्तते अधुना। तेषां ये प्रतिभागिनः सन्ति तेषां नामानि अहं वदामि तस्याः प्रतियोगितायाः। वर्षारानी भगिनी, सुषमा अग्रवाल भगिनी, मधु श्रीवास्तव भगिनी, स्वाति धायगुणे भगिनी, ज्ञानदा भगिनी, संध्या गुप्ता भगिनी। अस्तु सर्वादौ अहम् आह्वयामि वर्षारानी भगिनी। महोदय सर्वेभ्यो नमो नमः। ॐ श्री परमात्मने नमः। अथ 12 अध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वं परिभाषते ये चाप्यक्षरमव्यक्तं तेषां के यकवित्तमाः। श्रीभगवानुवाच मय्याविश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ता तमा मताः। ये त्वक्षरं मनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थं मचलं ध्रुवं शर्वेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। तेषाम् अव्यक्तानि सुखं देहबभ्यते। नमो नमः। अस्तु अग्रे अस्ति सुषमा अग्रवाल भगिनी। सुषमा भगिनी नास्ति। जी धन्यवाद महोदय। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुं। सर्वेभ्यो नमो नमः। परमात्मने नमः। श्रीमद्भगवद्गीता अथ 12 अर्जुन उवाच एवं सततयुक्ताये ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां
नित्ययुक्ता उपासते श्रद्धया पर्योपेतास्ते मे युक्ततमा मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तम् सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियं येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिर्वाप्यते। अस्तु नमो नमः धन्यवादः। जयतु संस्कृतं जयतु भारत। धन्यवादः भगिनी। अग्रे अस्ति मधु भगिनी। मधु श्रीवास्तव भगिनी। अस्ति वा? अस्तु, नास्ति सम्भवतः। अग्रे आवायामि स्वाति भगिनी, स्वाति धायगुणे भगिनी। सर्वेभ्यो नमो नमः। हरि ओम। कृपया संध्या महोदय माइक म्यूट करें। करोतु। सर्वेभ्यो नमो नमः। अहं गीतायाः 12 अध्यायस्य श्लोकं पठामि। श्रीपरमात्मने नमः। अथ 12 अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्य मव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् संयम्येन्द्रियग्रामौ सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्वाप्यते। अस्तु, धन्यवादः भगिनी। अग्रे अस्ति ज्ञानदा भगिनी। नमो नमः सर्वेभ्यः। अहम् अधुना 12 अध्यायस्य श्लोकान् गायामि। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 12 अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् संयम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्वाप्यते। धन्यवादः। धन्यवादः भगिनी। अग्रे अस्ति संध्या गुप्ता भगिनी। ओम श्री परमात्मने नमः। श्रीमद्भगवत्
षोडशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्य च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। नमो नमः। धन्यवादः भगिनी। अग्रे एकवारं पुनः अहं मधु श्रीवास्तव भगिनीं निवेदयामि। अस्ति वा अधुना आगता वा सा? अस्तु, न आगता। सर्वेभ्यो नमो नमः। ओम श्री परमात्मने नमः। अथ 12 अध्यायः संतुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यार्पितमनो बुद्धिः यो मद्भक्तः सा मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्ष भयोद्वेगे मुक्तो यः स च मे प्रियः। अन्तरिक्षा शुचिर्दक्षा उदासीनो गतव्यथः सर्वारंभ परित्यागी यो मद्भक्तः सा मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः सा मे प्रियः। समः शत्रौ च मित्रे च तथा माने अपमानयोः शीतोष्ण सुख दुखेषु समः संग विवर्जितः। नमो नमः। सर्वेभ्यो नमो नमः। धन्यवादः। अस्तु, अग्रे सरामः। एकक्षणं तिष्ठन्तु। अस्तु, अग्रे क्रमः अस्ति गीतगायन प्रतियोगितायाः ये प्रतिभागिनः सन्ति तेषां नामानि अहं वदामि। प्रियांशी भगिनी, लक्ष्मी प्रिया भगिनी, शिव नारायण महोदय, कादम्बिनी, मीना शाह, मीना मिस्त्री, गीता, कीर्ति कलौनी, लक्ष्मी गुप्ता। महोदय, अहं गीताश्लोकं पठिष्यामि। भवत्याः नाम ज्योत्स्ना कुलकर्णी नास्ति? अस्तु, भवती अपि प्रतियोगिता करोतु। भवती करोतु, तत्पश्चात् गीतगायन प्रतियोगिता भविष्यति। भवती करोतु पूर्वं। भगवत गीता और गीत गायन भी है। नमो नमः। ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः।
अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्च मूर्धौर्ध्वं प्रस्तातस्य शाखा गुणप्रवृद्धा विषयप्रबालः। अधश्च मूलानुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेन सुरूढमूलम् असङ्गशस्त्रेण रूढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्मुक्ता सुखदुःखसंज्ञैर्गच्छन्त मूढा पदमव्ययं तत् न तद्भासते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। धन्यवादः। नमो नमः। धन्यवादः भगिनी। अस्तु, अधुना आरभ्यते गीतगायन प्रतियोगिता। सर्वादौ आह्वयामि प्रियांशी भगिनी। प्रियांशी भगिनी। नमो नमः सर्वे। अहं मम विषय प्रियं भारतं संस्कृत गीतिका। प्रकृत्या सुरम्यं विशालं प्रकामं शरितारहारे ललालं निकामं हिमाद्रि ललाटे पदे च वसिन्धो प्रियं भारतं सर्वथा दर्शनीयं। प्रियं भारतं सर्वथा दर्शनीयं। धनानां निधानं धरायां प्रधानम् इदं भारतं देवलोकीनतुल्यं। यशो यस्य शुभ्रं विदेशेषु गीतं प्रियं भारतं तत् सदा पूजनीयं। प्रियं भारतं तत् सदा पूजनीयम्। अनेके प्रदेशा अनेके च वेशा अनेकानि रूपाणि भाषा अनेका परं यत्र सर्वे वयं भारतीया। प्रियं भारतं तत् सदा रक्षणीयं। प्रियं भारतं तत् सदा रक्षणीयं। वयं भारतीया स्वदेशं नमामः परं धर्म एकं सदा मानयामः। तदर्थं धनं जीवनं चार्पयामः। प्रियं भारतं मे सदा वन्दनीयं। प्रियं भारतं मे सदा वन्दनीयं। प्रियं भारतं मे सदा वन्दनीयं। जयतु भारतम्। अस्तु, धन्यवादः। अग्रे अस्ति लक्ष्मीप्रिया भगिनी। पुष्पा भगिनी, भवती म्यूट् करोतु। अग्रे क्रमः अस्ति लक्ष्मीप्रिया भगिन्याः। लक्ष्मीप्रिया भगिनी। अस्ति वा? अस्तु, नास्ति सा। अग्रे सरामः। अग्रे शिवनारायण महोदय। सर्वेभ्यो नमो नमः। भारतीयैकता साधकं संस्कृतं। भारतीयैकता साधकं संस्कृतं। भारतीयत्वसम्पादकं संस्कृतं। भारतीयत्वसम्पादकं संस्कृतं।
भारतीयैकता साधकं संस्कृतं ज्ञानपुञ्जप्रभादर्शकं संस्कृतं सर्वदानन्दसन्दोहदं संस्कृतं सर्वदानन्दसन्दोहदं संस्कृतं भारतीयैकता साधकं संस्कृतं भारतीयैकता साधकं संस्कृतं सर्वमस्तिष्कसंस्कारकं संस्कृतं सर्वमस्तिष्कसंस्कारकं संस्कृतं सर्ववाणी परिष्कारकं संस्कृतं सर्ववाणी परिष्कारकं संस्कृतं सत्पथ प्रेरणादायकं संस्कृतं सत्पथ प्रेरणादायकं संस्कृतं सद्गुणग्रामसन्धायकं संस्कृतं सद्गुणग्राम संधायकं संस्कृतं भारतीयैकता साधकं संस्कृतं भारतीयैकता साधकं संस्कृतं त्याग संतोष सेवा व्रतं संस्कृतं त्याग संतोष सेवा व्रतं संस्कृतं विश्वकल्याणनिष्ठायुतं संस्कृतं विश्वकल्याणनिष्ठायुतं संस्कृतं ज्ञानविज्ञानसम्मेलनं संस्कृतं ज्ञानविज्ञानसम्मेलनं संस्कृतं भुक्तिमुक्तिद्वयोद्वेलनं संस्कृतं भुक्तिमुक्तिद्वयोद्वेलनं संस्कृतं भुक्तिमुक्तिद्वयोद्वेलनं संस्कृतं भारतीयैकता साधकं संस्कृतं भारतीयैकता साधकं संस्कृतं शब्दलालित्यलीलावनं संस्कृतं शब्दलालित्यलीलावनं संस्कृतं चारुमाधुर्यधारागृहं संस्कृतं चारुमाधुर्यधारागृहं संस्कृतं विश्वचेतश्चमत्कारकं संस्कृतं विश्वचेतश्चमत्कारकं संस्कृतं पूर्वजानां यशस्मारकं संस्कृतं पूर्वजानां यशस्मारकं संस्कृतं भारतीयैकता साधकं संस्कृतं भारतीयैकता साधकं संस्कृतं साधकं संस्कृतं साधकं संस्कृतं साधकं संस्कृतं। धन्यवाद महोदय। सरस्वती सर्वेभ्यो नमो नमः। अस्तु, धन्यवादः महोदय। अग्रे क्रमः अस्ति कादम्बिनी भगिन्याः। कादम्बिनी भगिनी। नमो नमः सर्वेभ्यः। मम नाम कादम्बिनी। जय जय नंद किशोर हरे करुणामय श्रीधर देव हरे हरि मुरलीधर नाद हरे जगदीश्वर आदि मुकुंद हरे जय जय नंद किशोर हरे करुणामय श्रीधर देव हरे हरि मुरलीधर नाद हरे जगदीश्वर आदि मुकुंद हरे गुरुवायुदेशममरो मुकुंद मधुसूदनाय धीमहि हरिकेशवाय हरिमाधवाय हरिसुन्दराय धीमहि सदानन्दाय चिदानन्दाय सत्यधर्माय धीमहि विश्वरूपाय विश्वरेताय गोपी गोपाय धीमहि गोपवालाय गोपिकेशाय नारायणाय धीमहि
विश्वरूपाय विश्वरेताय गोपी गोपाय धीमहि गोपबालाय गोपिकेशाय नारायणाय धीमहि आदिदेवाय लोकनाथाय वेदान्तरूपणे पद्मनाभाय पद्मसनयनाय सन्दापनासने श्रीनिवासाय श्रीनिधीशाय श्रीलक्ष्मीकान्तने भुजङ्गशयनाय गगनसदृशाय वैकुण्ठाधिपते पुरुषोत्तमा गोविन्द परमात्मा हरे अरविन्द अपराजिता भयनाशा धरणीधर ऋषिकेशा गुरुवायुदेश ममरो मुकुन्द मधुसूदनाय धीमहि हरिकेशवाय हरिसुन्दराय हरिमाधवाय धीमहि सदानन्दाय चिदानन्दाय सत्यधर्माय धीमहि विश्वरूपाय विश्वरेताय गोपी गोपाय धीमहि गोपबालाय गोपिकेशाय नारायणाय धीमहि विश्वरूपाय विश्वरेताय गोपी गोपाय धीमहि गोपबालाय गोपिकेशाय नारायणाय धीमहि। धन्यवादः। एतत्तु कदाचित् स्तुति वर्तते। स्तुति महोदय, संस्कृतगीतं नास्ति इति। आमां यथा धीरज महोदय उक्तवन्तः तथैव अहं केवलं श्रुतवती, किन्तु गणना अत्र न भविष्यति। निर्णायक महोदय निर्णयं स्वीकुर्युः। आमाम्। अस्तु, अग्रे क्रमः अस्ति मीना शाह। मीना भगिनी। ॐ सर्वेभ्यः नमो नमः। भवतु भारतम्। भारतं भारतं भवतु भारतम्। भारतं भारतं भवतु भारतम्। शक्तिसमृतं युक्तिसमृतं शक्तिसमृतं युक्तिसमृतं शक्तियुक्तिसमृतं भवतु भारतम्। शक्तियुक्तिसमृतं भवतु भारतम्। शस्त्रधारकं शास्त्रधारकं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतम्। शस्त्रशास्त्रधारकं भवतु भारतम्। रीतिसंस्कृतं नीतिसंस्कृतं रीतिसंस्कृतं नीतिसंस्कृतं रीतिनीतिसंस्कृतं भवतु भारतम्। रीतिनीतिसंस्कृतं भवतु भारतम्। कर्मनैष्ठिकं धर्मनैष्ठिकं कर्मनैष्ठिकं धर्मनैष्ठिकं कर्मधर्मनैष्ठिकं भवतु भारतम्। कर्मधर्मनैष्ठिकं भवतु भारतम्। भुक्तिसाधकं मुक्तिसाधकं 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 मुक्तिमुक्तिसाधकं भवतु भारतम्। मुक्तिमुक्तिसाधकं भवतु भारतम्। भारतं भारतं भवतु भारतम्। अस्तु, धन्यवादः। अग्रे अस्ति मीना मिस्त्री भगिनी। मीना मिस्त्री भगिनी। नमः सर्वेभ्यः। अहम् एकं गीतं गायामि। गीतस्य शीर्षकः अस्ति संस्कृतेन सम्भाषणं कुरु।
संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु यत्र यत्र गच्छसि पश्य तत्र संस्कृतं संस्कृतेः संरक्षणं कुरु जीवनस्य परिवर्तनं कुरु जीवनस्य लक्ष्यमस्ति किम् जीवनस्य लक्ष्यमेव संस्कृतस्य वर्धनम् स्फूर्तिरस्ति तत्र प्रीतिरस्ति स्फूर्तिरस्ति प्रीतिरस्ति संस्कृतस्य वर्धने जिजीविषाम संस्कृताय रक्षयाम संस्कृतिं समर्पयाम संस्कृताय जीवनम् संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु समर्पयाम संस्कृताय जीवनं जागृयाम वयं प्रेरयाम सर्व हिंदु सोदरान् संपिबाम वयं पाययाम संस्कृतामृतं सदा देशहितचिन्तनं विना यस्य जीवनं व्यर्थमेव तस्य गर्यजीवनम् संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु ऐक्यमस्तु अचल बुद्धिरस्तु ऐक्यमस्तु अचलतास्तु संस्कृताभिमानिनां धीरतास्तु नैव भीतिरस्तु धीरतास्त्वभीतिरस्तु मासु उदासीनता मातृभूमिसेवनं दीनदलितरक्षणं संस्कृतप्रचार एव जीवनम् संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु धन्यवादः अस्तु अग्रे अस्ति गीता भगिनी हरि ओम् एका सूचना इतोपि यत् मध्ये कोऽपि येषाम् अभवत् ते न गच्छन्तु कृपया कारणं निर्णयं श्रुत्वा सर्वेपि गच्छेयुः अस्तु अस्तु गीता भगिनी अस्ति वा अस्तु नास्ति अग्रे चलामः कीर्ति भगिनी गीता गुणे इति कीर्ति कलोनी सा शृणोति गीता गुणे महोदय सर्वेभ्यः नमस्काराः परम आदरणीयः अस्य कार्यक्रमस्य अध्यक्षमहोदयः निर्चिरविवेकिनः निर्णायकमण्डलाः अन्याश्च उपस्थिताः सर्वे विद्वांसः उत्तरप्रदेश संस्कृत संस्थानेन श्रीकृष्णजन्माष्टम्या उपलक्ष्ये ऑनलाइन माध्यमेन आयोजितायां प्रतियोगितायां प्रतिभागं कुर्वन् अहं संस्कृतगीतं श्रावितुम् इच्छामि। अत्रत्यः त्रुटयः विद्वद्भिः क्षन्तव्याः। आया हि रे आया हि रे याहि रे याहि रे याहि रे याहि रे याहि याहि रे याहि रे याहि रे याहि रे याहि विहायसि सरागरश्मि चन्द्रमः
तनोति सान्द्रोऽसि मञ्जुचन्द्रिकाः विहायसि सरागरश्मि चन्द्रमा तनोति सान्द्रोऽसि मञ्जुचन्द्रिका सिन्दूरावघोषिता रोदसी कंदरा सिन्दूरावघोषिता रोदसी कंदरा यान्तु यान पात्र चालका सुधीवरा यान्तु यान पात्र चालका सुधीवरा आया ही रे आया ही रे आया ही रे याहि रे याहि रे याहि रे याहि रे याहि याहि रे याहि रे याहि रे याहि रे याहि चंद्रहासमज्जिता तामसी प्रिया सर्वदेह कांति पुंज मंजुवल्गना चंद्रहासमज्जिता तामसी प्रिया सर्वदेह कांति पुंज मंजुवल्गना निश्चला विभासते तारलोचना निश्चला विभासते तारलोचना यान्तु यान पात्र चालका सुधीवरा यान्तु यान पात्र चालका सधीवरा आया ही रे आया ही रे आया ही रे याहि रे याहि रे याहि रे याहि रे याहि याहि रे याहि रे याहि रे याहि रे याहि सागरेण चुम्बिता चंद्रिका मुदा सागरेण चुम्बिता चंद्रिका मुदा राजते विलास हास लास्य चित्रिता राजते विलास हास लास्य चित्रिता रागणीव भासते रागरंजिता रागणीव भासते रागरंजिता यान्तु यान पात्र चालका सधीवरा यान्तु यान पात्र चालका सधीवरा आया ही रे आया ही रे याहि रे याहि रे याहि रे याहि रे याहि याहि रे याहि रे याहि रे याहि रे याहि धन्यवादः धन्यवादः। अग्रे अस्ति लक्ष्मी भगिनी। नमो नमः सर्वेभ्यो। वन्दे सदा स्वदेशम् एतादृशं स्वदेशं गङ्गा पुनातिभालं रेवाकटिप्रदेशं वन्दे सदा स्वदेशं काशी प्रयाग मथुरा वृन्दाटवी विशाला द्वारावती सुकाञ्ची विदिशादितीर्थमाला शम्भूषयन्ति कामम् यस्य प्रशान्तवेषं गङ्गा पुनातिभालं रेवाकटिप्रदेशं वन्दे सदा स्वदेशं सलिलं सुधा मधुरितं पवनोऽपि गन्धवाही चरितं विकल्पकलितं धर्मोदयावगाही यत्राङ्गणं शबलितं कौतूहलैर्शेषं गङ्गा पुनातिभालं रेवाकटिप्रदेशं वन्दे सदा स्वदेशं गायन्ति यस्य देवा शुभगीतकानि नित्यं सर्वे भवन्तु
सन्तु सुखिनो यस्यैतदेव कृत्यम् अभयप्रदोपदेशाः शमयन्ति पापलेशं गङ्गा पुनाति भालं रेवाकटिप्रदेशं वन्दे सदा स्वदेशं वन्दे सुलोकतन्त्रं वन्दे सशक्तदेशं वन्दे स्वतन्त्रदेशं वन्दे विशालदेशं वन्दे स्वतन्त्रदेशं वन्दे विशालदेशम्। एक निमेष वैष्णवी अस्तु, महोदया, धन्यवादः। वैष्णवी भगिनी एक निमेष। लक्ष्मी गुप्ता महोदया भवती कस्याः छात्रा अस्ति, कस्यां कक्षायां पठति? क्षम्यतां, कस्याः छात्रा अस्ति भवती? लक्ष्मी गुप्ता महोदया शृणोति भवती? आम् आम् महोदय, क्षम्यताम्। ओम दत्ते महोदय की कक्षा करोतु। तो आप और भी कक्षाएं करती हैं किसी की? महोदय प्रथम स्तरीय ओम दत्त द्विवेदी और शशिकांत द्विवेदी द्वितीय स्तरीय। अच्छा, क्योंकि आपने यही गीत 3 बजे जो अभी प्रतियोगिता हुई उसमें भी आपने गाया है, तो उस जगह आपको दूसरी प्रतियोगिताओं में आम् आम् महोदय, शशिकांत द्विवेदी महोदय से समानं गीतं भवती उभयत् तत्र स्थानं तत्र गीतवती न भवती, तत्रापि अत्रापि, तो आपको दूसरी प्रतियोगिता में भाग लेना था। एक ही प्रतियोगिता आपने दोनों जगह में भाग लिया, वही गीत आपने गाया है। अस्तु, इदानीम् अग्रे। महोदय अहं न जानामि। अस्तु, अग्रे चलामः। एकवारं पुनः लक्ष्मीप्रिया भगिनीम् अहम् आह्वयामि, यतोहि पूर्वं सा न आसीत्, अधुना सा आगतवती वा? लक्ष्मीप्रिया भगिनी अस्ति वा? वैष्णवी भगिनी, गीता गोणे महोदय कदाचित् न अस्ति, तस्याः स्थाने ज्योत्स्ना महोदया गीतं गातुं शक्नोति वा? तस्याः स्थाने समयः अतिक्रमति महोदय। ज्योत्स्ना महोदया अस्ति वा? अमित महोदय समयः अधिकः, अधुना निर्णयः अपि अवशिष्टः अस्ति, निर्णयः अपि वक्तव्यः। सा अस्ति, यदि सा गीतापाठे न ज्योत्स्ना महोदय गीता अस्तु भगिनी करोतु। तस्याः नाम आम्, हम गायामि। आं गाय। नमो नमः। नमो नमः। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। नाद ब्रह्ममयी जय वागीश्वरी, नाद ब्रह्ममयी जय वागीश्वरी, शरणं ते गच्छामः। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। त्वमसि शरण्या त्रिभुवनधन्या, सुरमुनिवन्दितचरणा, नवरसमधुरा कविता मुखरा, स्मितरुचिरुचिराभरणा। जय जय हे भगवती सुरभारती, तव चरणौ प्रणमामः। आसीना भव मानसहंसे, आसीना भव
मानस हंसे कुंद तुहि न शशि धवले हर जड़ताम कुरु बुद्धि विकासम सीत पंकज तनु विमले जय जय हे भगवती सुर भारती तव चरणं प्रणमामः ललित कलामयी ज्ञान विभामयी ललित कलामयी ज्ञान विभामयी वीणा पुस्तक धारिणी मतिरास्तां नो तव पद कमले ऐकुंठा विषहारिणी जय जय हे भगवती सुर भारती तव चरणं प्रणमामः जय जय हे भगवती सुर भारती तव चरणं प्रणमामः तव चरणं प्रणमामः तव चरणं प्रणमामः। धन्यवाद। अस्तु, धन्यवादः। प्रतियोगिताः अत्रैव समाप्ताः। अग्रे समयः अस्ति परिणामस्य, अतः भाषण प्रतियोगितायाः परिणामघोषणाय अहं निवेदयामि अस्माकं निर्णायक महोदयं नूतन महोदयं। नूतन महोदय। अस्तु, तावत् सः आगच्छति तावत् वयं गीता प्रतियोगितायाः परिणामं शृणुमः। अतः अहं निवेदयामि अस्माकं निर्णायक महोदय योगेश महोदयम्। माइक अनम्यूट करें। म्यूट। योगेश महोदय भवान म्यूट अस्ति, अनम्यूट कीजिए कृपया। आप म्यूट हैं। हाँ, अधुना सम्यक् अस्ति। गीता का जो अभी प्रतियोगिता हुई है उसमें गीता श्लोक में ज्ञानदा जी प्रथम स्थान, द्वितीय स्थान संध्या गुप्ता जी और तृतीय स्थान सुषमा अग्रवाल जी को प्राप्त हुआ है गीता श्लोक प्रतियोगिता में। हमने अपना निर्णय सुनाया है 3 स्थानों तक, जिनमें प्रथम, द्वितीय एवं तृतीय स्थान के क्रमशः ज्ञानदा जी, संध्या गुप्ता जी और सुषमा अग्रवाल जी प्रथम, द्वितीय एवं तृतीय स्थान को प्राप्त किए। आम्, धन्यवादः महोदय। अधुना भाषणप्रतियोगितायाः नूतनमहोदयं निवेदयामि। नूतनमहोदय निर्णयं श्रावयतु। सर्वेभ्यः नमो नमः। भवतां सर्वेषां कृते कृष्णजन्माष्टम्याः संस्कृतदिवसस्य संस्कृतसप्ताहस्य च शुभकामनाः। अत्यन्तम् आनन्ददायकमासीत्। सर्वेपि अहमहमिकया तत्र भागग्रहणं कृतवन्तः। सर्वासु प्रतियोगितासु अत्यन्तम् आनन्दस्य तत्र अनुभवः जातः। संस्कृतभाषणप्रतियोगितायां तत्र विज्ञा महोदया, प्रेमकान्त महोदया, शशिबाला महोदया, हर्षदा महोदया एवं च अमेय महोदया एते आसन्। तत्र सर्वेपि सम्यक्तया एव भाषणं कृतवन्तः। यः विषयः आसीत् सर्वसमस्या समाधाने संस्कृतं परमौषधम्। सेना सर्वेपि प्रयासं सम्यगेव कृतवन्तः, तथापि निर्णयः श्रावणीयः। अतः तत्र संस्कृत भाषणप्रतियोगितायां यथा अहं श्रुतवान्, यथा नियमः आसीत् तदनुसारं प्रथमः भवति श्रीमान् प्रेमकान्तमहोदयः, तथैव द्वितीयस्थानं प्राप्नोति हर्षदा महोदया, एवं च
तृतीयस्थानं प्राप्नोति शशिबाला महोदय। यद्यपि सर्वेपि सम्यक्तया एव भाषणं कृतवन्तः, परन्तु यथा निर्णयः करणीयः भवति तत्र सीमाः भवन्ति, तदनुसारं प्रेमकान्तमहोदयः प्रथमः, हर्षदा महोदया द्वितीया, शशिबाला महोदया तृतीयस्थानं प्राप्नोति। धन्यवादाः। धन्यवादः महोदयः। अग्रे गीतगायन प्रतियोगितायाः परिणामघोषणायाः अहम् आह्वयामि अस्माकं प्रशिक्षिका डॉक्टर स्तुति भगिनी। आम्, धन्यवादः। तो अत्र संयुक्तेन मम समीपे अस्ति निर्णयः उभयोः निर्णायकयोः। एक क्षणम् अहं पश्यामि। अधस्तात् वदामि अहम्। अधस्तात् अस्ति तृतीय स्थाने ज्योत्स्ना भगिनी, द्वितीय स्थाने अस्ति प्रियांशी, प्रथम स्थाने अस्ति कीर्ति कालोनी। पुनः वदामि, तृतीय स्थाने अस्ति ज्योत्स्ना, द्वितीय स्थाने प्रियांशी, प्रथम स्थाने कीर्ति कालोनी। धन्यवादः। अधुना एतत् निर्णयं जातम्। अग्रे सारयामि अहं निवेदिका महोदयाम्। अस्तु, धन्यवादः स्तुति भगिनी। ये केपि अत्र स्थानं लप्तवन्तः तेषां कृते शुभकामनाः। अग्रे ये केपि अत्र प्रतिभागं कृतवन्तः, अस्माकं निर्णायक महोदयाः अत्र आगताः, ये केपि अत्र उपस्थिताः सन्ति, तेषां धन्यवादज्ञापनाय अहं निवेदयामि ओम दत्त द्विवेदी महोदयम्। धन्यवादाः सर्वेभ्यः, नमो नमः। सर्वेभ्यः जन्माष्टमी पर्वणः हार्दिक्यः शुभकामनाः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय संस्कृत भाषा शिक्षा कक्षाणां माध्यमेन श्री कृष्ण जन्माष्टम्याः उपलक्ष्ये आयोजित गीता श्लोक संस्कृत गीत भाषण प्रतियोगिताः इत्यस्मिन् विषये प्रतियोगिता सत्रं समाचर्यते। तस्यन्तर्गते आयोजिते कार्यक्रमेऽस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनं च। अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मन्मध्ये समागताः सन्ति। तावदहं समागतेभ्यः विद्वन्मान्येभ्यः अस्य कार्यक्रमस्य नीरक्षीर विवेकेभ्यः निर्णायकेभ्यः श्री नूतन विष्णु रेग्मी वर्येभ्यः आचार्य यदा वदामि अनुज सहित आचार्य योगेश तिवारी वर्येभ्यः हार्दं धन्यवादं विज्ञापयामि। यतोहि व्यस्तेषु समयेषु अत्र कार्यक्रमेऽस्मिन् भवन्तः समयं दत्तवन्तः। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः अपि हार्दं धन्यवादं विज्ञापयामि। भाषा विभागस्य मान्य सचिवेभ्यः श्री आलोक महोदयेभ्यः अपि हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र भाषण योजनायाः योजना प्रभारी रूपेण
तत्र श्री भगवान सिंह चौहान महोदयाः, अस्माकं प्रशिक्षण प्रमुखाः अभिभावकाः, सुधीष्ट मिश्र महाभागाः, तत्र प्रशिक्षण समन्वयकाः आचार्य धीर मैथाणी, दिव्यरंजनः, श्री सुश्री राधा शर्मा इति एतेभ्यः अपि हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृतवद्भ्यः डॉक्टर स्तुति गोस्वामी, वैष्णवी, अमित सामवेदी, दीपमाला च इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमेऽस्मिन् मंगलाचरणं, गीतिका प्रतियोगितायाम् अपि प्रतिभा प्रदर्शनं ये केपि इति एतेषु भागेषु कार्यक्रमेषु भागग्रहणं कृतवन्तः तेभ्यः शिक्षार्थिभ्यः, अन्येभ्यः उपस्थितेभ्यः, योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः, अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पौनः पुण्येन सर्वेभ्यः सादरं धन्यवादाः। भवतः अपि धन्यवादः महोदय। अग्रे कार्यक्रमः समाप्तिं याति, अतः समाप्तौ शान्तिमन्त्राय अहं निवेदयामि दीपमाला भगिनी। दीपमाला भगिनी। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। नमो नमः। अस्तु, नमो नमः, नमस्कारः, धन्यवादः। श्वः पुनर्मिलामः। अस्तु, गच्छन्तु। नमो नमः। कासो भवति महोदय। आम्, धन्यवादः।